श्रीहनुमान् रक्षासोत्र श्रीगणेशाय नमः प्रणम्य श्रीगणेशञ्च श्रीरामं मारुतिं तथा रक्षामिमां पटेत् प्राज्ञः श्रद्धा भक्तिसमन्वितः शिरोमे हनुमान् पातु बालं पवननन्दनः अञ्जनेयोः दुशो पातु रामचन्द्रप्रियश्रुतिः प्राणं पातु महावीरो मुखं लक्ष्मणप्राणतः जिन्वामनोजवं पातु कण्ठं पातु जितेन्द्रियः स्कन्दौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वं वरं पातु हृदयं सर्वशक्तिमान् मत्यं पातु महातेजाः सागरलङ्घनः रामदूतः कटीपातु शक्तिनीराक्षसीन्द्रजिता ऊरुपुच्छा बलं पातु भीमागर्वपहारकः जानुनी श्रीप्रदम् पातु जङ्गेलङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मेकायं मकरध्वजजन्मदः ಏತಾಂ ರುದ್ರೋ ಬಲೋಪೇತಾಂ ರಕ್ಷಾಂ ಸುಕೃತಿ ಪಟೇತ್ ಸದೀರ್ಘಾಯು ಸುಖಿ ಪುತ್ರಿ ಬಲವಾನ್ ಬುದ್ಧಿ ಮಾನುಭವೆತ್ ಇತಿ ಶ್ರೀ ಹನುಮಾನ್ ರಕ್ಷಾಸೂತ್ರ ಸಂಪೂರ್ಣ ಸ್ನೇಹಿತರೆ ಈ ವಿಡಿಯೋ ನಿಮಗೆ ಇಷ್ಟವಾದಲ್ಲಿ ಲೈಕ್ ಮಾಡಿ ಶೇರ್ ಮಾಡಿ ಕಮೆಂಟ್ ಮಾಡಿ ಹಾಗೂ ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಧನ್ಯವಾದಗಳು